नमः सर्वेभ्यः। सरदार वल्लभ भाई पटेल जन्म जयंती अवसरे समायोजिते आंतरजालीय राष्ट्रीय कवि सम्मेलने अहम श्रुति संस्कृतिः लौह पुरुषम सरदार वल्लभ भाई पटेलम अधिकृत्य एकाम स्वरचिताम कवितां प्रस्तौमि। मम कवितायाः शीर्षकम् सरदारस्य स्वप्निलं भारतम्। वल्लभ भाई पटेलो पूर्णं यस्य नाम तेनाङ्ग्लशासनोपरि कृतं नियन्त्रणम्। गुजरात प्रदेशस्य धन्यो नडियादो ग्रामः तस्य कर्म वीरस्यात्र शुभदिने जन्म। देशादपाकर्तुम् आङ्ग्लान् अक्रीडत् सर्वाक्षान् देशवासिभ्यः कुशलं नेतृत्वं दत्तवान्। देशस्यास्य दरिद्रांश्च श्रमिकान् कृषकान् दर्शितवान् आशां दर्शितवान् स्वप्नान्। तन्नेतृत्वे कृषकाणां शुद्रम् आन्दोलनं गृहीत्वद् बर्दोल्याश्च सत्याग्रहरूपं बापोः खेड़ा संघर्षाय मूर्तरूपं दत्तं स्वस्य मातृभूम्यै सोढं सहर्षं च कष्टं। भारत मातुः मुक्तये सोपि नैकवारं सहर्षमेव गत्तवान् स्वयं कारागारं। असंभवेन तस्य न क्वचित् साक्षात्कारः देशभक्तिः कर्मनिष्ठा तन्मते च राजनीतेः सारः। ज्वालितोऽग्निः सर्वहृदयेषु देशोपरि मर्तुं राजसत्ता विभागोऽपि तदधीने देशमेकीकर्तुं। न्यभालयत् भारतस्य गृहमन्त्रालयं निर्मितवान् देशस्य मृत्तिकां त्यागतपस्ययोर्देवालयम्। उपप्रधानमन्त्रिणो न्यभालयत् महत्कार्यभारं देशविरोधी तत्त्वानां कृत्वा बहिष्कारं विघटक स्वप्नानां च विध्वस्तीकरणं कृत्वा विनिश्चितं भारतस्य तेनैकीकरणं। देशे पुनः प्राचलत् तदर्थं स्वतंत्रताक्रांतेः महाचक्रवातं आदर्शश्च गांधीतस्य महाव्यक्तित्वस्य। किन्तु यूनां बहूनां च स एव आदर्शः। दूषितां राजनीतिं च स्वच्छीकर्तुं प्रायतत यदा राजनीति पंडितैश्च मतभेदो भवत् तस्य तदा। तस्योदार देशभक्तेः ऋणी चास्ति प्रत्येकं मानवः भारतीयानाम् अस्माकं स एवास्ति हृदय सरदारः। विदेशीनाम् आक्रान्तॄणां चूर्णीकृतं सर्वं अभिमानं सोमनाथ भग्न मंदिरस्य कृतं विनिर्माणं तस्य शिरा प्रशिरासु प्रावहत्तु देशप्रेम लौहं तच्छरल जीवनेन सर्वेषां नो मनोविमोहितं। लौहपुरुषेण कृतं भारतीय चिन्तानां हरणं आवश्यकं देशभक्ति शिरोमणेः तस्याद्य स्मरणं। सरदारेण कृतो यश्च देशाय प्रयत्नः तत्समक्षं प्रभाहीनः भारतरत्न सम्मानः। संस्थिता भारत भूमौ सरदारस्य एकताख्या मूर्तिः अद्याप्यवशिष्टा केषाञ्चिच्च स्वप्नानां सम्पूर्तिः। भारतस्य विकासश्च आरोक्ष्यति स्टैचू ऑफ यूनिटी वत् लक्ष्यं वयं सर्वे निर्मास्यामः सरदारस्य स्वप्नानां भारतं। धन्यवादाः।